श्री संकष्ट चतुर्थी व्रत पूजा कथे संकष्ट चतुर्थी संकष्टच श्री लक्ष्मी श्रीलक्ष्मी प्रसीदतो ऋषया ऊजु दारिद्राशोककष्टाधैपीडिताम्नां च वैरिभी राजश्रेष्ठे नृपे सर्वे क्रियते किं शुभार्तिभिः धनहीनैर्नरैस्कन्दसर्वोपद्रवपीडितै विद्यापुत्रगृहपृष्ठे रोगयुक्ते शुभार्तिभिः कर्तव्यं किं वदोपायं पुनः क्षेमार्थसिद्धये स्कन्दोवाच शृणुध्वं मुनयः सर्वे व्रतानमुत्तमं व्रतम् सङ्कष्टं तरुणं नाम सम्पत्तिसुखदायकम् एनोपानेन सङ्कष्टं तरन्ति भुवि देविनः यद्व्रतम् देवकी पुत्रः कृष्णो धर्माय दत्तवान् आरण्ये शीशमानाय पुनः क्षेमाय सिद्धये यथा कथितनान् पूर्वं गणेशो मातरं प्रति तथा कथितवान् श्रीषो द्वापरे पाण्डवान् प्रति ऋषयगोचो यथा कथिनवानम्बां पार्वतीं श्रीगणेश्वरः तथा प्रच्छन्ति मुनयो लोकानुग्रहकाङ्क्षिणः स्कन्दवाचः पुराकृतयुगे पुण्ये हिमाचलसुता सती तपस्तप्तवती तब भूरितेन लब्धशिवपते तदस्मरत् हेरम्बं गणेशं पूर्वजं सुतम् तत्क्षणादागतम् दृष्ट्वा गणेशं प्रति प्रच्छति पार्वत्युवाचः तपस्तरतं मया घोरं दुश्चरं लोमहर्षणम् न प्राप्तः समायकान्तो गिरीशो मम वल्लभः सङ्कष्टतरणम् दिव्यं नारद उक्तवान् त्वदीयं यद्व्रतं तावत् कथयस्व पुरातनम् तत् श्रुत्वा पार्वतीवाक्यं सङ्कष्टतरणं व्रतम् प्रीता कथितवान् देवो गणेशो ज्ञानसिद्धितः गणेशो वाचा श्रावणे बहुले पक्षे चतुर्थान्तु विबोधये गणेशं पूजयित्वा तो चन्द्रयार्घ्यम् प्रदापयेत् पार्वत्युवाच क्रियेते केन विधिना किं कार्यरतिञ्च पूजनम् उद्यापनं सदा कार्यम् मन्त्राकेस्यस्तु पूजने ध्यानं श्रीगणेशस्य गणेशवदविस्तरात् गणेश उवाच चतुर्थाम् प्राथरुत्थाय दन्तधावनपूर्वकम् ग्रह्यं व्रतमिदं पुण्यसङ्कष्टहरणम् शुभम् कर्तव्यमिति सङ्कल्पवृत्तेऽस्मिन् गणपं स्मरेत् स्वीकारमन्त्रीराहारोऽस्मि देवेशयाव चन्द्रोदयो भवेत् भोक्ष्यामि पूजयित्वायम् सङ्कष्टा तारा इव समाम् एवं सङ्कल्प्य राजेन्द्र कृत्वा कृष्णतिलैं शुभैः अग्निकन्दुविधायव पश्चात्पोज्जोगणाधिपं त्रिभिर्मासस्तदर्थेन तृतीयांशेन वा पुना वा प्रतिमा क्रियते मम माशमात्रा त्वदर्भस्था तृतीयांशेन वा पुना हे मा भावे तुरोप्यस्य रामस्यापि यथा सुखं सर्वथैव दरिद्रेण क्रियते मृण्मयी शुभा वित्तशां न कर्तव्यं कृतीकार्यं विनश्यति जलपूर्णवस्त्रयतं कुम्भं तस्याग्रतो न्यसेत् पद्ममष्टदलैं कार्यं गन्धपुष्पै प्रपूजयेत् गणेश उवाच एवं व्रतन्तु कर्तव्यं प्रतिमासं यावज्जीवन्तु वा वर्षाणि कविशन्ति पार्वती अशक्त्यापेकवर्षं वा व्रतिमानमघाशिवा उद्यापनं प्रकर्तव्यं चतुर्थ्यां श्रवणे शिसिते स्वीकारश्च तथा हार्य सङ्कष्टहरणे गणाधीशं तथाचारं सर्वशास्त्रविशारदम् श्रद्धया प्रार्थयेदादो तेनोक्तं विधिमाचरेत एकविषं सेविप्राश्चवस्त्रलङ्कारभूषणे पूजयोद्घोहिरण्याधैर्वत्वाग्नो विधिपूर्वकम् होमद्रव्यं मोदकाश्वतिलयुक्ता प्लुता प्लुतः अष्टोत्तरसहस्रं वा नो चेदष्पत्तरं शतम् अष्टाविंशतिसङ्ख्यां कैमोदकैर्वा शर्खरैम् अशक्तोष्ठो शुभां स्तूलाञ्जुहुया जा वेदसी वैदिकेन च मन्त्रेण आगमोक्तेन तथा अथवा नाम मन्त्रेण कुर्याथ्यता विधि पुष्पमण्टपिका कार्य गणेशाह्लादकारिणे पूजयेतत्र गणपं भक्तसङ्कष्ठनाशनम् गीतावादित्रनिनदैर्भक्तिभावपुरस्कृतैम पुराणवेदनिर्गोषैस्तोषयेच्च गणधिपम् एवं जागरणं कार्यं शक्त्यादानादिकं ता तथा सपत्नेकमधाचार्यं दोषयेद्वस्त्रभूषणैम् उपानः छत्रगोदानकमण्डलुजलाधिभिः शय्यावाहनभूदानाधनधान्यगृहादिभिः यथाशक्त्या प्रकर्तव्यं दारिद्राभावविचित्तौ एकविशन्ते विप्राणश्च गजासो विघ्नराजश्चलम्बोदरशिवात्मजो वक्रतुण्डः शोपकर्णः कुब्जशैव विनायकः विघ्ननाशो हि विकटो वामनः सर्वदैवतः सर्वार्तिनाशी भगवान् विघ्नहर्ता च धूम्रकः सर्वदेवाधिदेवश्च सर्वे षोडशमैस्मृतः एकदन्तः शूर्पकर्णो भालचन्द्रो गणेश्वरः गणपश्चैकविंशश्च सर्व एते गणेश्वर दुर्गोपेन्द्रश्च रुद्रश्च कुल् भवेत् विशेषणाष्टशङ्काकैर्मोदकैर्हवनं स्मृतम् एवं कृते विधानेन प्रसन्नोऽहं न संशयः ददामि वाञ्छितान् कामान् तद्व्रतं मत्स्य कुरु श्रीकृष्णवाच एवं तु कथितं सर्वं गणेशेन स्वयं नृपा पार्वत्यौ तत्कृतं राजन्व्रतं सङ्कष्टनाशनं व्रतानानेन सर्दाब्धे प्राप्तशम्भुं पतिस्वकम् तत्कुरुष्व महाराजव्रतं सङ्कष्टनाशनं चतुर्थे सङ्कष्टा नाम सन्देन कथिता ऋषिभिलोककामैस्त्रे लोके ततमिदं व्रतम् सूत उवाच कृतं युधिष्ठरेणेतद्राज्यकामेन वैद्विच तेन शत्रुन्निहत्या च स्वराज्यं प्राप्तवान् स्वयम् तस्मात् सर्वप्रयत्नेन व्रतं कार्यं विचक्षणैः येन धर्मार्थकामश्च मोक्षश्चापि भवेत् किल या करोति व्रतं विप्रा सर्वकामार्थसिद्धिदम् सर्वाञ्छितसर्वाञ्छितफलप्राप्ते पश्चाद्गणपतिं व्रजेत् यदा यदा पदं विप्रा नरः प्राप्नोति सङ्कटाम् तदा तदा प्रकर्तव्यं ब्रतं सङ्कष्टनाशनम् त्रिपुरं हन्तुकामेन कृतं देवेन शूलिना त्रैलोक्यभृतिकामेन महेन्द्रेण तथा कृतं रावणेन कृतं पूर्वं वालिबन्धनसङ्कटे स्वकीयं प्राप्तवान् राज्यं गणेशस्य प्रसादतः सीतान्वेषणकामेन कृतं वायुसुतेन च सङ्कल्पदृष्टवान् सोऽयम् सीतारामप्रिया पुरा दमयन्त्या कृतम् पूर्वम् नडान्वेषणकारणात् सा नैषदं लेभे पुण्यश्लोकं द्विजोत्तमः अहल्यापीपतिं लेभे गौतमं प्राणवल्लभम् विद्यार्थे लभते विद्यां धनार्तेर्धनमाप्नुयात् पुत्रार्थे पुत्रमाप्नोति रोगात् प्रमुच्यते. इति श्रीस्कन्दपुराणे सङ्कष्टचतुर्थी व्रतकथा समाप्तम्